तमहं भजामि। यस्मिन्द्रगोपमतवेन्द्र महोत्स्वकर्मा भक्तानुरूपफलभाजनमातनोति कर्माणि निर्दहति किन्तु च मत्पुरुषः कल्पतरवो द्रुमा भूमिश्चिन्तामणिगणमयी तोयममृतम् कथागानं नाट्यं गमनमपि वंशी प्रियसखी चिदानन्दं ज्योतिः परमपि तदेशाद्भाग्यो वा प्रदति न हि यत्रापि समयः भजेष्वेतद्दीपं तमहमिह गोलोकमिति यं विनन्तस्ते सन्तकृष्णः सच्चिदानन्दविग्रहः अनादिरादिर्गोविन्दः सर्वकारणकारणम् चिन्तामणि प्रकरसद्मसुकल्पवृक्ष लक्षावृतेषु सुरवीरविपालयन्तम् लक्ष्मी सहस्रशं नियतप्रकाशम् गोविन्दमादिपुरुषम् चिन्मय सदुज्ज्वल विग्रहस्य गोविन्दमादिपुरुषं तमहं भजामि। अद्वैतमच्युतमनादिमनन्तरूपम् आद्यं पुराणपुरुषं नवयौवनं च वेदेषु दुर्लभमदुर्लभमात्मभक्तो गोविन्दमादिपुरुषं तमहं भजामि। यच्चक्षुरेश सविता सकलग्रहाणां राजा समस्तसुरमूर्तिरशेषतेजाः यस्याज्ञया भगवान की जय, गोपाल गोपाल की जय, राधा माता भगवान की जय। हरे कृष्णा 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 हरे हरे। द्रुमा भूमिश्चिन्तामणिगणमयी तोयममृतम् कथागानं नाट्यं गमनमपि वंशी प्रियसखी चिदानन्दं ज्योतिः परमपि तदा स्वात्यमपि च स यत्र क्षीराब्धिः स्रवति सुरभिभ्यश्च सुमहान् निमेषाद्वाक्यो वा व्रजति न हि यत्रापि समयः भजेष्वेतद्दीपं तमहमिह गोलोकमिति यं विनन्तस्ते सन्तक्षिति विरलचारा कतिपये।